द्वितीय अध्याय सांख्ययोग। संजय उवाच तं तथा कृपयाविष्ट मश्रुपूर्णाकुले क्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदन। श्रीभगवानुवाच कृतस्त्वाकस्मलमदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन। क्लेव्यं मास्मगत पार्थ नैतत्त्वजिपपद्यते क्षुद्रहृदयद्रौबल्यं त्यक्तोत्तिष्ठ परन्तपः। अर्जुनोवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन ईशोभिः प्रतिजोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैततविद्मु कतरन्नगरीयो जदवजयेम जदिमान जयेयु। जाने वहन्त्वान् किरीविषाम स्ते अवस्थिताः प्रमुखे धातृराष्ट्राः। कार्पण्यदोष पहत स्वभावः पृच्छामि त्वां धर्म समूढचेताः। यच्छेयस्यानि स्थितं रोहितनमे शिष्यस्तेऽहं साधिमां त्वं प्रपन्नं। न हि प्रपश्यामि ममाप्यनुद्याद् जछो कमुछो क्षणमिन्द्रियाणाम्। अवाप्य भूमा वसपद्ममूर्धं राज्यं सुराणामपि चाधिपत्यं। संजयोवाच एवमुक्त्वा हृषीकेशं गूढकेश परन्तपः जजोज्ज इति गोविन्द मुक्त्वा तृष्णा बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वदः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादं च भाससे गतासु न गतांश्च नानुशोचन्ति पंडिताः। न त्वेवाहं जितुनासं न त्वं नेमिनाधिपः न चैव न भविष्याम सर्वे वैयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरः तथा देहान्तरप्राप्ति धीरस्थत्र न मुह्यति। मात्रा स्पर्शेषु कौन्तेय शीतोष्ण सुखदायदः आगमापायितो नित्या स्तं स्थितिक्षस्व भारत। जाहि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखं सुखं धीर समृत्वय कल्पते। नासतो विद्यते भावो
नाभावो विद्यते सदा सतः उभयोरपि दृष्ट्योऽन्त स्तनयोस्तस्य सत्त्वतत्त्वदर्शिभिः अविनाशं तु तदविधि येन सर्वं मितं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुर्महति अन्तावन्त इमे देहा नित्यशक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत न जायते म्रियते वा कश्चित् न्यायं भूत्वा भविता न भूय अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमानः शरीरे देवाविनाशिनं नित्यं नयनमजमव्ययं कथं स पुरुष पार्थ कङ्घातयति हन्तिकम् प्रांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नान्यानि संजाति नवानि देहि नैनं छिन्दति शस्त्राणि नैन्यं दहति पावकः न सैन्यं क्लेदयजिन्ताप्यो न शोषयति मारुत अच्छेद्योऽयमद्य अयमक्लेद्यो शेष्यो एव च नित्य सर्वगतस्ताणु रचलोऽयं सनातनम् अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुर्महर्षि अथं चैन नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहु नैन्यं शोचितुमर्हसि जातस्य हि ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवत् वदति तथैव चान्यः आश्चर्यवचेन मन्यः शृणोति श्रुत्वाप्येन वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्व भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्मोऽधिजुज्याश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं स्वखेन क्षत्रिया पार्थ लभन्ते युद्धमादृश्यम् अथ चत्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हत्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययं सम्भावितस्य च कीर्तिरमरणादतिरिच्यते भद्राद्रणादो परतं मंस्यन्ते त्वं महारथा
देशां च त्वं महामतो भूत्वा जास्य शिलागमम् अवाच्यवादंश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततदुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भास्यसे महीं तस्मादुत्तिष्ठ कुन्तय युद्धाय कृतनिश्चय सुख दुःखे समकृता लाहलाभो जयाजयो तत्त्वयुद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा चेति हिता संख्ये बुद्धिर्योगे त्वमां शृणु बुद्ध्वा युक्ते जया पार्थ कर्मबन्धं प्रहास्यसि नेहाविक्रमणा स्वस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि रेकेह कुरनन्दन बहुशाख्या ह्यनन्ताश्च बुद्धयो अव्यवसायिनं जामिमं पुष्पितं वाचं प्रवदन्त्यविपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्म कर्म फलप्रदं क्रियाविशेषबहुलं भोगेश्वर्यगतिं प्रति भोगेश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रयोन्य विषय वेदा नैस्त्रिगुण्यो भवार्जुनो निर्द्वन्द्व नित्यसत्त्वस्थो निर्जोगक्षम आत्मवान् जवानर्थ उतपाने सर्वतः पंप्लुतो दले तावान् सर्वेषु देवेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भो रमाते संगोस्त्वकर्माणि योगस कुरु कर्माणि संज्ञं त्यक्त्वा धनञ्जय सिद्ध्यौ समकृत्वा सामत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोग धनञ्जय बुधौ शरणमनित्या कृपणा फलहेतवः बुद्धियुक्ते जहातिह उहे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगकर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्ता महिषिण जन्मबन्ध विनिर्मुक्त्वा पदं गच्छन्त्यनामयम् ददाते मोहकलिकं कलिलं बोधिर्वती तरिष्यन्ति तदा गन्तासे निर्वेदं शोचव्यस्य श्रुतस्य च श्रुति विप्रतिपन्नाते यदा स्नास्यति निश्चला समाधान वचला बुद्धि तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभासेत किमासीत व्रजते किम्। श्री भगवान उवाच प्रलहाति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तवोच्यते। दुःखेष्वनुद्विग्नप्राणमना
सुखेषु विगत स्पृह वीतराग भय क्रोध स्थित धीर्मुच्यते जसर्वत्रानभिस्नेहो ततप्रोप्य शुभाशुभं नाभिनन्दति न द्वष्टि तस्य प्रज्ञा प्रतिष्ठितं यदा संहरते चायं कुर्मो अंगानि सर्वशः इंद्रियाणि इंद्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यतपोह्यपि कौन्तेय पुरुषस्य विपश्चित इंद्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः नानि सर्वाणि संयम्य युक्तसीद्मतपरः वशेन यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायते विषयान् पुंसः संगंस्तेषु प्रजायते संगात् संजायते काम कामात् क्रोधाभिजायते क्रोधात् भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यन्ति रागद्वेष विमुक्तेस्तु विषयानिन्द्रियश्चरम् आत्मवशैर्वधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपलायते प्रजायते प्रसन्नचेतसो ह्यासु बोधिर्पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति रसान्तस्य कुतः सुखम् इंद्रियाणां हि चरतां जन्मनोऽनुविधीयते तदस्य हरति प्रज्ञं वायुर्नामव्यवायं भविष्यति तस्माज्जस्य महाबाहो निगृहीतानि सर्वशः इंद्रियाणि इंद्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठितः जानिषा सर्वभूतानां तस्या जागर्ति संयमी जस्यां जागृति भूतानि सा निशा पश्यतो मुनि अपूज्य मानवचलं प्रतिष्ठा समुद्रमाप प्रप्ससि जतवत ततवत कामं ज प्रवसन्ति सर्वे न शान्तिमाप्नोति न कामो कामी विहाय कामाय जो सर्वान् पुमांश्चरति निःसृख निर्मम निरहंकारो सशान्तिमधिगच्छति एषा ब्रह्मी स्थिति पार्थो नैन्यं प्राप्य विमुह्यति स्थित्वा श्यामन्तकाले अपि ब्रह्म निर्वाणमृच्छन्ति। इति श्री महाभारते शतसहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भागवत गीता सोपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगे नाम द्वितीयोऽध्याय। भीमस्यापि रणभंगो मुनिरापि मतिभ्रमं यदि शुद्ध्यवा शुद्ध्यं मम दोष न विद्यते। ओम शांति शांति शांति।